चतुष्षष्ट्या तन्त्रै सकलमधिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रै पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामः क्षितिरथ रविः शीतकिरणः स्मरोऽहं सश्चक्रस्तदनुजपरामारहरयः अमीहृल्लेखाभिर्स्त्रिशत्रुभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नाम वयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निर्दायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुदिशतैः शरीरत्वं शम्भोक्षशिबिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशि शुचीनाम विषये निरालोके अलोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवे मपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विदूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजे हंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भयः पय इव तव स्वादिष्टाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्रा यादृष्टिः शिशिरमुपचारं रचयति तटित्वं त्वं शक्त्या तिमिरपरिपन्तिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्येन्द्रधनुषं तव श्यामं मेदं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्
तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरस महाताण्डवनटम् उमाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके देवी नारायणी नमोऽस्तु ते।